सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्तो वृत्वा अत्यतिशाग्रहं पुरुषैवदघं सर्वं यद्भूतमित्यभाव्यं भूतं तत्त्वशिशानः इदानीनादिरोहातिः ईदवनस्य महिमा अतोऽद्यैक्च पुरुषः पादो स्वशभूतानि श्रीपादस्य दन्दिः श्रीपादोद्भवपुरुषः पादोऽस्यैव भावोत्पन्नः उतो विश्वचक्रमः शासनाशने अभिः तस्मद्वीरजायतः विराजो आदिपुरुषः जातो अत्यर्चितः अस्मद्भूमिमदोब्रः यत्पुरुषेण अभीशः देव यजमदन्तः वसन्तो आसदाज्यम् सप्तसमीतकृतः देव यद्वज्यं तन्मनः वदन् पुरुषं पशुं तं यज्ञं वरीषि प्रोक्षान् पुरुषं जातमाकृतः तेन देवायन्तः साध्य ऋषिअच्चहे तस्माद्याज्यसृतः समृद्धं वृषादाज्यं पशुघ्नस्ताक्रे अभिवान् हरिण्यङ्ग्रमाच्चहे तस्माद्याज्यसृतः विषसमानी जज्जिरे चन्द्राग्निसज्जिरे तस्मद्यजस्तायतः तस्मदन्तकेचोभयादतः गावोः अजिज्जिरे तस्मत् जाता जावः यतपुरुषं व्यादधो